कर्तुं कारयितुं च योग्यता सिद्धिमनुगृहाण तथास्तु योग्यं करिष्ये। सूत्रवती समेदाय श्रीमते विश्वक्सेनाभिप्रसिदाहवे स विश्वक्षोऽस्मान्द्वे श्रियञ्च वयं दुष्पः स विश्वक्सेनाभिप्रसिदाहवे। ॐ भूः ॐ भुवः हस्ताय धीमहि तन्नः सेनाधिपं प्रचोदयात्। यः रखिये ॐ भूर्भुवः परिपादया गोविन्दा ॐ भूर्भुवस्वः वीरमुद्यद्दिनेशनिभमुल्लसदूर्ध्वपुण्ड्रं रूपं दवास्तु यतिराजदृशोर्ममाग्रे। हरिः दक्षिणे पार्श्वे श्री सीतारामस्वामिकरकमलसञ्जातानां श्रीमधुसूदनाचार्यस्वामिचरणानां मङ्गलाशासनपूर्वकं यथार्थं भाण्डयुत्यर्थं शान्त्यर्थं वृद्ध्यर्थं तुष्ट्यर्थम् अभ्युदयार्थञ्च समानतन्त्रेण येभिः ब्राह्मणैः सहवाचनम् अभ्युदयपुण्यापयामि शोभनार्थे क्षेमाय पुनरागमनाय च। ईश्वरीकुं सर्वभूतादात्ताभिः भगवये श्रिया ॐ धनुर्धरायै विद्महे धर्मसिद्ध्यै च धीमहि तन्नोधरा प्रचोदयात्। ॐ ग्रीष्महे वृत्तपुतनो वृत्तशरद्वरुषास्तु वितन्नोऽस्तु तेषामृतूनाकं शतशारदानान्निवादये रामभये स्याम्। ॐ शन्नो देवी रकण्डया भवन्तु वीतये सिंहोरभिश्रवन्तु नः। समदो वदेम धनश्चन्द्रगुम् ॐ भद्रासनाय नमः। ॐ आ कलशे दुधापति पवित्रे परिच्छते उक्थैर्वयज्ञेषु वर्धते। ॐ शन्नो देवी रभिष्टया गो भवन्तु वीरये विज्ञोरभिश्रवन्तु नः। नारिकेण समुद्भूता दिनेन्द्र सम्पदा शिखया दुरितं सर्वं पापं पीडाञ्च मेरुदा। स हि रत्नानिदा सुरे सुपाति सुपिता भगः भागञ्चित्तमीमहे। सुवर्णपात्रं मधोषणाय दीप्तज्वालाय सर्वतो रक्षरक्षमाञ्ज्वल ज्वलदुष्ट अर्घ्यं समर्पयामि पाद्यं समर्पयामि पौरुषस्तस्य भारे देहनः युजदीव मातरः तस्मारङ्गमावो यस्य क्षया यजन्वदा। अरुणाक्षाय नमः ॐ प्रतापपते नमः ॐ प्रोर्ध्वज्वालाभिरञ्जिताय नमः। शोभाय
ఏతే సర్వే దవాదే హస్తార్క్ష్యో అరిష్టనేమిః ఓం అష్టౌ దేవా మధవ సౌమ్యాః యజ్ఞం వాన్ రజసః పరస్తాత్ ఓం మృధ్యాస్మవ్యే నమసో వసద్యా వహీశ్వానరో రశ్మిభిర్మా పునాదో ద్యావా పృథివీ పయసాపయోభిః బృహద్భిస్సవిదస్రభిః అగ్నేరక్తధారం సహస్రధారం అపరిమితధారం మచ్చిత్రం అక్షయ్యం భగవాన్ వాసుదేవ పునాదో భగం రాజానం వరుణమగ్నిమన్వారభామహే ఆదిత్యం సూర్యం బ్రహ్మాణం చ బృహస్పతిం ఓం దేవస్య త్వాదవిదో ప్రథవేశ్వినోర్బాహుభ్యాం వాద్యం.